वृषशैलाधिप एव दैव तन्नः वृषभद्रेश्वर एव दैव तन्नः फणिशैलाधिप एव दैव तन्नः भगवान् वेङ्कट एव दैव तन्नः श्रीश्रीनिवासः परदैव तन्नः श्रीश्रीनिवासः परमम् धनन्नः श्रीश्रीनिवासः कुलदैव तन्नः श्रीश्रीनिवासः परमागजन्नः भद्राव्ये भाग्यलक्ष्मेः करदलकमले सर्वदा दानलक्ष्मेः दोर्दण्डे वीरलक्ष्मेः हृदयतलसि देवोदकारुण्यलक्ष्मेः खड्गाग्रे शौर्यलक्ष्मेः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मेः सर्वाङ्गे सौम्यलक्ष्मेः मलितविजयताम् सर्वसाम्राज्यलक्ष्मेः श्रीर्वर्चस्वमायश्च मालाज्ञमावेधाच्च भमानम् महीयते लाभम् शतसंवत्सरम् दीर्घमायोः श्रियकान्ताय कल्याणनिलये निधये श्रीवेङ्कटनिवासाय श्रीनिवास